दुर्गासूक्तम्। ॐ जातवेदसे सुनवाम सोममरातीयतो निदहाति वेदः। स नः पर्षदति दुर्गाणि विश्वानावेव सिन्धुन् दुरितात्यग्निः। तामग्निवर्णां तपसा ज्वलन्तीं वैरोचनीं कर्मफलेषु जुष्टाम्। दुर्गां देवीगुं शरणमहं प्रपद्ये सुतरसितरसे नमः। अग्ने त्वां पारयानव्यो अस्मात् स्वस्तिभिरति दुर्गाणि विश्वा। पूश्च पृथिवी बहुला न उर्वीभवा तोकाय तनयाय संयोः। विश्वानिनो दुर्गाः जातवेदः सिन्धुन्ननाव दुरितातिपर्षि। अग्ने अत्रिवन्मनसा गृणानोऽस्माकं बोध्यविता तनूनाम्। तनाजितगं सहमानमुग्रमग्निगुं हुवेम परमः सधस्तात्। स नः पर्षदति दुर्गाणि विश्वाक्षामद्देवो अतिदुरितात्यग्निः। प्रत्नोषि कमीढ्यो मध्वरेषु स नच्चाहोता नव्यश्च सत्सि। श्वाञ्च आग्ने तनुवं पिप्रयस्वास्मभ्यं च सौभगमायजस्व। गोभिर्जुष्टमयुजो निषक्तं तवेन्द्रविष्णोरनुसञ्चरेम। नाकस्य पृष्ठमभिसंवसानो वैष्णवीं लोक इह मादयन्ताम्। ॐ कात्यायनाय विद्महे कन्याकुमारि धीमहि तन्नो दुर्गिः प्रचोदयात्। ॐ शान्तिः शान्तिः शान्तिः।